राष्ट्रपतिना रामनाथ कोविंदेन अद्यापि राष्ट्रपतिभवने सैन्यकर्मिणः एतद्वर्षीयैः वीरतापुरस्कारैः विशिष्टसेवालङ्करणैः च सम्मानयिष्यन्ते। राष्ट्रपतिना ह्यः देशरक्षायां रताः अष्टोत्तरशतं वीराः अप्रतिमशौर्यबलिदानार्थं वीरतापुरस्कारैः सम्मानिताः। पूर्वैशिया देशानां सामुद्रिक सुरक्षा सहयोग संबद्धं पंचमं शिखर सम्मेलनम् अद्य प्रभृति कोलकाता नगरे आरप्स्यते। दिनद्वयस्य अस्य सम्मेलनस्य आयोजनम् ऑस्ट्रेलिया भारताभ्यां मिलित्वा कृतमस्ति। सम्मेलने सामुद्रिक सुरक्षादि विषये चर्चा भविष्यति। कोविड महामारीं सम्मुखीकर्तुं प्रवर्तितस्य सर्वाधिक प्रभावी संघर्षस्य सूच्यौषधप्रदानाभियानस्य अन्तर्गतं देशे अधुनावधि लाभार्थिभ्यः 1,17 कोटितः अधिकाः मात्राः दत्ताः। गतसायं 7 यावत् 63,98,165 च जनाः कोविड प्रतिरोधी सूच्यौषधानि प्राप्तवन्तः। आंध्रप्रदेश कर्नाटकयोः अतिवृष्टेः प्रकोपः अनुवर्तते। तमिलनाडौ कृतौ विभागेन 5 दिनेभ्यः प्रबलवृष्टेः अनुमानं कृतम्। तमिलनाडौ जलविप्लव प्रभावितेषु क्षेत्रेषु केन्द्रीयदलेन क्षतीनाम् आकलनं कृतम्। जर्मनी डेन्मार्कयोः कोविड-19 संक्रमणस्य प्रकरणेषु सततं वृद्धिः भवति। जर्मनी राष्ट्राध्यक्षा एंगेला मर्केलः कोरोना प्रसारम् अवरोद्धुं कठोरपदक्षेपान् ग्रहीतुं घोषणा कृता। अमेरिकया जर्मनी डेन्मार्काभ्यां डू नॉट ट्रैवल इत्येषा सञ्चेतना प्रसारिता। अभिवादये, अहमस्मि दीप्ति शर्मा। अत्र भवतां स्वागतम् एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे। अथ वार्ताः। राष्ट्रपतिना रामनाथ कोविंदेन अद्य अपि राष्ट्रपतिभवने सैन्यः कर्मिणः एतद्वर्षीयैः वीरतापुरस्कारैः विशिष्टसेवालङ्करणैः च सम्मानयिष्यन्ते। तत्रान्तरे ह्यः देशरक्षायां रताः अष्टोत्तरशतं वीराः अप्रतिमशौर्यबलिदानार्थं वीरतापुरस्कारैः सम्मानिताः। पाकिस्तानं विरुध्य वायवीयाक्रमणार्थं नायकः ग्रुप कैप्टन अभिनन्दनः वीरचक्रेण सभाजितः। जम्मूकश्मीरे पञ्चातङ्कवादिनां व्यापादनाय दिवंगतं मेजर विभूति डोंडियालं समेत्य 23 वीरेभ्यः शौर्यचक्रं दत्तम्। 28 वीराः परमविशिष्टसेवापदकेन 53 च अतिविशिष्टसेवापदकेन सम्मानिताः। पूर्वैशिया देशानां सामुद्रिक सुरक्षा सहयोग संबद्धं पंचमं शिखर सम्मेलनम् अद्य प्रभृति कोलकाता नगरे आरप्स्यते। दिनद्वयस्य अस्य सम्मेलनस्य आयोजनम् ऑस्ट्रेलिया भारताभ्यां मिलित्वा कृतमस्ति। विदेशमन्त्रालये पूर्वीयक्षेत्रप्रकरणानां सचिवा रीवा दास गांगुली केन्द्रसर्वकारस्य प्रतिनिधित्वं करिष्यति। सम्मेलने सामुद्रिक सुरक्षायाः संसाधनसूचनयोः आदानप्रदानविषये, विज्ञान प्राविधिक सहयोगस्य विषये, महामारी संबद्ध प्रबंधन विषये च चर्चा भविष्यति। राष्ट्रियान्वेषणाभिकरणेन जम्मूकश्मीरे मानवाधिकार कार्यकर्ता खुर्रम परवेजः निगडितः। खुर्रम परवेजः आतंकी वित्तपोषणाय आक्षिप्तः अस्ति। अभिकरणेन जम्मूकश्मीरे विविध स्थानेषु सहसान्वीक्षणं कृतम्। अभिकरणेन सोनवर स्थले परवेजस्य आवासे, श्रीनगर स्थिते तस्य कार्यालये चापि सहसा अन्वेषणं कृतम्। कोविड महामारीं सम्मुखीकर्तुं प्रवर्तितस्य सर्वाधिक प्रभावी संघर्षस्य सूच्यौषधप्रदानाभियानस्य अन्तर्गतं देशे अधुनावधि लाभार्थिभ्यः 1,17 कोटितः अधिकाः मात्राः दत्ताः। गतसायं 7 यावत् 63,98,165 च जनाः कोविड प्रतिरोधी सूच्यौषधानि प्राप्तवन्तः। यूरोपे पुनः एकदा कोरोना प्रकरणेषु वृद्धिः दृश्यते। एतद् अभिलक्ष्य विश्व स्वास्थ्य संघटनेन चिन्ता प्रकाशिता अस्ति। वैश्विक स्तरे कोविड संक्रमणस्य 99% प्रकरणानि डेल्टा प्रकारणानि सन्ति। अपरतः भारते स्थितिः नियन्त्रिता दृश्यते। केन्द्र प्रशासनं साम्प्रतमपि सततं राज्य शासनैः सह सम्मिल्य
कोरोनां सम्मुखीकर्तुं कार्याणि सम्पादयति। 530 दिनानाम् अनन्तरं देशे गतासु 24 होरासु केवलं 8488 च नूतनानि कोरोना प्रकरणानि पुष्टिकृतानि। गतदिने 12510 च कोरोना रोगिणः स्वस्थाः जाताः। सम्प्रति राष्ट्रियस्तरे कोविड रोगिणां स्वस्थतामितिः 98.31% अस्ति। केन्द्रीय स्वास्थ्य मंत्री मनसुख मांडविया सोमवासरे मणिपुर, मेघालय, नागालैंड, पुद्दुचेरी सदृशैः राज्यैः सह समीक्षोपवेशने कोरोनां सम्मुखीकर्तुं गृहीतान् उपायान् अभिलक्ष्य सविस्तरं चर्चितवान्। केन्द्रीय वित्तमन्त्रिणा निर्मला सीतारमणेन श्रीनगरस्य राजबाग इति स्थाने आयकर भवनस्य आवासीय परिसरस्य च उद्घाटनं कृतम्। अस्मिन् अवसरे जम्मूकश्मीरस्य राज्यपालः मनोज सिन्हा अपि उपस्थितः आसीत्। केन्द्रीय वित्तमन्त्रिणा कथितं यत् एतेन आयकर भवनेन श्रीनगरस्य जनाः लाभान्विताः भविष्यन्ति। यात्रायाः द्वितीये दिवसे अद्य निर्मला सीतारमणः वित्तीय समावेशने क्रेडिट आउटरीच इति कार्यक्रमे च भागं ग्रहीष्यति। वित्तमन्त्रिणा कथितं यत् प्रधानमन्त्री विकास कार्यक्रमान्तर्गतम् अस्मिन् केन्द्रशासित प्रदेशे बहवः परियोजनाः परिपूरिताः, अपि च भविष्ये अपि एतादृशाः कार्यक्रमाः आयोजयिष्यन्ते। For today enabling a permanent own building for the income tax, which I am very honored to come and serve here to inaugurate and be with you all in this context. It is now for all of us to work together to serve the people of Kashmir, to make sure that development reaches them. The importance of collecting legitimate tax is understood, and also a transparent process through which we can explain how that money gets spent. मुख्य निर्वाचनायुक्तेन सुशील चंद्रा इति एतेन राज्यानां मुख्य निर्वाचनाधिकारिणः निर्दिष्टाः यत् ते मतदातॄणां सूचेः शुद्धता एवञ्च मतदानकेन्द्रेषु आवश्यक सौविध्यानां निरीक्षणं कुर्युः। निर्वाचनायोगेन नवदिल्ल्यां राज्यानां केन्द्रशासित प्रदेशानां च मुख्य निर्वाचनाधिकारिणां सम्मेलनम् आयोजितम्। एतस्य उद्देश्ये स्तः मतदातृसूचेः मतदानकेन्द्राणां च समीक्षणम्। सुशील चंद्रा इति एतेन कथितं यत् ते पंजीकरण संबद्धम् आवेदनानि कृत्यं शीघ्रं समापयेयुः। सम्मेलने मुख्यरूपेण चर्चिताः विषयाः आसन् प्रचल्यमानानि विशेष सारांश संशोधनानि, अभिलक्ष्य चर्चा, प्राविधिकानुप्रयोगानां समीक्षणम्, ईवीएम वीवीपीएटी उपकरणानाम् उपलब्धता, मतदान कर्मचारिणां प्रशिक्षणं चेति। आयोगेन निर्वाचन संबद्ध नियमानां संग्रह रूपस्य सूचना पुस्तकस्य अपि लोकार्पणं कृतम्। देशस्य दक्षिणराज्येषु अतिवृष्टेः प्रकोपः अधुनापि प्रचलति। अतिवृष्टिकारणात् अधुना यावत् 24 जनाः मृत्युं प्राप्ताः, अपि च बहवः लुप्ताः सन्ति। अतिवृष्टिकारणात् कृषिः अपि प्रभाविता अस्ति। राज्यस्य मुख्यमन्त्रिणा बसवराज बोम्मई इति एतेन कृषकेभ्यः सहायता राशेः घोषिता। तेन उक्तं यत् अनया अतिवृष्ट्या शस्यम् अतिप्रभावितं जातम्। 3.43 हेक्टेयर परिमिते क्षेत्रे शस्यं प्रभावितम्, अपि च अनेन 1.5 लक्ष कृषकाः प्रभाविताः जाताः। साहाय्यराशिरूपेण 30+100 कोटि रूप्यकाणां घोषणा कृता। मुख्यमन्त्रिणा उद्घुष्टं यत् येषां गृहाणि विनष्टानि तेभ्यः 1 लक्ष रूप्यकाणि प्रदास्यन्ते। आंध्रप्रदेशे अतिवृष्टेः प्रकोपः अनुवर्तते। राज्ये चित्तूर जनपदे 18 ग्रामेभ्यः सञ्चेतना प्रसारिता अस्ति। चित्तूर, कडपा, नेल्लोर, अनन्तपुर जनपदेषु 20,000 जनाः सुरक्षितेषु स्थानेषु प्रापिताः सन्ति। भारतीय जनता पार्टी दलस्य राष्ट्रीयः अध्यक्षः जगत् प्रकाश नड्डा द्विदिवसीयायाम् उत्तरप्रदेश यात्रायाम् अस्ति। गतदिने सः गोरखपुरे निर्वाचन केन्द्र प्रमुखाणां सम्मेलने सहभागम् अकरोत्। राज्यस्य मुख्यमन्त्री योगी आदित्यनाथः अपि तेन सह उपस्थितः आसीत्। सम्मेलने श्री नड्डा विरोधी दलानि आक्षिप्तवान्।
तेन राज्यस्य मुख्यमंत्री भृशं प्रशंसितः। योगी आदित्यनाथः उक्तवान् यत् उत्तरप्रदेशस्य विधानसभा निर्वाचनेषु एकतः प्रधानमन्त्रिणः नरेन्द्रमोदिनः नेतृत्वे भारतं समर्थराष्ट्रत्वेन स्थापयितुं सन्नद्धं भाजपादलमस्ति, अपरतः भारतस्य अपमानने रताः जिन्ना समर्थकाः। मित्रों, ये क्या राजनीति है? ऐसे लोग जो देश के साथ भ्रमित करने का काम करते हैं, उनको अगर सबक सिखाने का मौका आता है तो चुनाव का मौका आता है। जनता का आह्वान कीजिए कि कमल के बटन पर अंगुली दबा करके नए भारत के निर्माण में योगी जी के साथ और मोदी जी का साथ देते हुए आगे बढ़ने के लिए हम काम में जुटे। नवदिल्ल्यां ह्यः भारत विकास परिषदः जन्मशताब्दी समारोहस्य आयोजनम् अभवत्। अत्र राष्ट्रिय स्वयंसेवक संघस्य प्रमुखः मोहन भागवतः सहभागम् अकरोत्। समारोहे कोरोनाकाले सेवाकार्यार्थम् अनेके महानुभावाः सम्मानिताः। समारोहे सम्बोधनावसरे श्री भागवतः उक्तवान् यत् भारत विकास परिषद समाजस्य प्रबुद्धानां समर्थानां च जनानां समूहः अस्ति। तेन उक्तं यत् भारतं विश्वगुरुपदे स्थापयितुम् अस्माभिः प्रयतितव्यम्। साम्राज्य पर सूर्यास्त नहीं होता, ऐसी कीर्ति जिनकी थी, कितने लोगों के और भूतकाल को उन्होंने मिटा दिया। आज वो अंधेरे में है, अपने पीछे देखते तो उनको अंधेरा ही दिखता है। उन सब आक्रमणों को झेलकर भी आज हम जिंदा है, हिंदुस्तान है। किस लिए है? भारत उठ रहा है। भारत इसके लिए उठ रहा है, केवल महाशक्ति कहलाने के लिए नहीं उठ रहा है। भारत को क्या करना है? महाशक्ति बन के। आज जो महाशक्ति बन गए, उन्होंने क्या किया? दुनिया पर डंडा चलाने के अतिरिक्त और बड़ी बड़ी सुनहली घोषणा के पीछे अपने स्वार्थ साधने के अतिरिक्त क्या किया? हमको नहीं बनना है वैसा, हम विश्वगुरु बनेंगे। गोवायाम् अनुवर्तमाने इफ्फी इति अन्ताराष्ट्रिय चलचित्र महोत्सवे ह्यः तृतीये दिने वर्ल्ड पेनोरमा प्रभागान्तर्गतं द अनबैलेन्स्ड नामकं स्पेनिश चलचित्रं प्रदर्शितम्। एतद् अतिरिच्य क्षेत्रीयभाषाणां चलचित्राणाम् अभिनेतारः अपि अनारतम् अत्र स्वप्रतिभा प्रदर्शनं कुर्वन्ति। एतद् हि अस्य समारोहस्य 52तमं संस्करणम् अस्ति। महोत्सवे केचन दर्शकाः संगीतस्य आनन्दम् अनुभवन्ति। कतिपयाः अन्ये च गोवा राज्यस्य संगीतं श्रुत्वा मोदन्ते। संस्कृत क्षेत्रे विश्वस्तरीयं संघटनम् अस्ति संस्कृत भारती संघटनम्। प्रतिवर्षम् एतस्य संघटनस्य 3 दिवसीयम् अखिल भारतीयम् उपवेशनम् आयोज्यते। एतस्मिन् वर्षे उपवेशनं नवंबर मासस्य 29 दिनाङ्कतः 21 दिनाङ्कं यावत् मेरठ विश्वविद्यालये आयोजितम्। समग्र भारतात् उपचतुःशतं दायित्ववन्तः चिताः कार्यकर्तारः एतस्मिन् सम्मेलने भागग्रहणं कृतवन्तः। संस्कृतक्षेत्रे करणीयानां कार्याणां योजना विषये, शिक्षानीति विषये च अत्र चिन्तनं जातम्। ध्यातव्यमस्ति यत् संस्कृत भारती संघटनं 10 दिनेषु निःशुल्कं संस्कृत सम्भाषणं शिक्षयति। गतवर्षे एतेन संघटनेन कोरोना काले मनः स्वास्थ्य रक्षणार्थं प्रायः 1 लाख जनेभ्यः आभासीय माध्यमेन संस्कृतं पाठितम्। येषु चिकित्सकाः, अभियन्तारः, व्यवसायिनः च प्रभूतसंख्यायां सन्ति। एतत् वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।